ॐ श्री वेदपुरुषाय नमः। हरिः ॐ। युञ्जानः प्रथमं मनस्तत्त्वाय सविता धियः अग्निर्ज्योतिर्निचाय पृथिव्या अध्या भरत। युक्तेन मनसा वयं देवस्य सवितुः सवे स्वर्ग्याय शक्त्या युक्त्वाय सविता देवान् स्वर्जतो धिया दिवं बृहज्ज्योतिः करिख्यतः सविता प्रसुवातितान्न युञ्जते मन उत युञ्जते धियो विपरा विपरस्य बृहतो विपश्चितः विहोत्रा दधे वयुना विदेक इन्महि देवस्य सवितुः परिष्टुतिः। जुजेवां ब्रह्म पूर्व्यन्नमोभिर्विश्लोक एतु पथ्येव सूरेः शृण्वन्तु विश्वे अमृतस्य पुत्रा आये धामानि दिव्यानि तस्थुः। यस्य प्रयाणमन्वन्य इद्ययुर्देवा देवस्य महिमानमोजसा यः पार्थिवानि विममेष एतशो रजागुंसि देवः सविता महित्वना। देव सवितः प्रसुवजज्ञं प्रसुवजज्ञपतिं भोगाय दिव्यो गन्धर्वः केतपुः केतन्नः पुनातु वाचस्पतिर्वाचन्नः स्वदतु। इमन्नो देव सवितर्जज्ञं प्रणय देवाव्यग्ं सखिविदग्ं सतराजितं धनजितग्ं स्वर्जितम् ऋचास्तोमग्ं समर्धय गायतरेण रथन्तरं बृहद्गायत्रवर्तनि स्वाहा। देवस्य त्वा सवितुः प्रसवेऽश्विनोर्बाहुभ्यां पूषणो हस्ताभ्याम् आददे गायतरेण छन्दसाङ्गिरस्वत्पृथिव्याः सदस्थादग्निं पुरेख्यमङ्गिरस्वदा भरत्रैष्टुभेन छन्दसाङ्गिरस्वत अभ्रिरसिनार्जसि त्वया वयमग्निगुं शकेम खनितुगुं सदस्थ आ जागतेन छन्दसाङ्गिरस्वत हस्त आधाय सविता बिभ्रद भृगुं हिरण्ययीम् अग्निर्ज्योतिर्निचाय पृथिव्या अध्या भरदा नुष्टुवेन छन्दसाङ्गिरस्वत प्रतुर्तं वाजिन्नाद्रववरिष्ठामनुसंवतम् दिवि ते जन्म परममन्तरिक्षे तव नाभिः पृथिव्यामधियो निरित। युञ्जाथाग्रासभं जुवमस्मिन्यामे बृखण्वसु अग्निं भरन्तमस्मयुम् योगे योगे तवस्तरं वाजे वाजे हवामहे सखाय इन्द्रमूतये। प्रतुर्वन्ने झवकरामन्नसस्ति रुद्रस्य गाणपत्यं मयो भूरेहि। उर्वन्तरिक्षं वीहि स्वस्ति गव्योतिरभयानि कृण्वन् पूषणा सयुजा सह। पृथिव्याः सधस्थादग्निं पुरेख्यमङ्गिरस्वदा भराग्निं पुरेख्यमङ्गिरस्वदच्छे मोग्निं पुरेख्यमङ्गिरस्वद्भरिख्यामः। अन्वग्निरुखसा मकरमख्यदन्वहानि प्रथमो जातवेदाः। अनुसूर्यस्य पुरुतरा चरस्मिन्ननुदिया वा पृथिवी आततन्थ। आगत्य वाजिधुवानग्ं सर्वामृधो विधुनुते। अग्निग्ं सधस्थे महति चक्षुषा निचिकीखते। आक्रम्य वाजिन् पृथिवीमग्निमिच्छरुचा त्वम्। भूम्या वृत्वायनो ब्रूहि जतः खनेमतं वयम्। द्योस्ते पृष्ठं पृथिवी सदस्तमात्मान्तरिक्षग्ं समुद्रो जोनिः। विख्याय चक्षुषा त्वमभितिष्ठ पृतन्यतः। उत्क्राम महते सौभगायास्मादास्थान द्रविणोदावाजिन्। वयग्स्याम सुमतौ पृथिव्या अग्निं खनन्त उपस्थे अस्याः। उदक्रमी द्रविणोदावाजर्वाकः सुलोकग्ं सुकृतं पृथिव्याम्। ततः खनेमस्प्रतीकमग्निग्स्वरुहाण अधिनाकमुत्तमम्। आत्वा जिघर्मि मनसा घृतेन प्रतीक्षियन्तं भुवनानि विश्वा। पृथुन्तिरश्चा वयसा बृहन्तं व्यजिष्ठमन्यैरभसन्दृशानम्। आविश्वतः प्रत्यञ्चं जिघर्म्य रक्षसा मनसा तज्जुखेत। मर्जस्रेस्प्रिययध्वर्नो अग्निर्न विमृशे तन्वा जर्भुराणः। परिवाजपतिः कविरग्निर्हव्यान्यक्रमीत। दधद्रत्नानि दाशुषे। परित्वाग्ने पुरं वयं विप्रग्ं सहस्य धीमहि। धृषद्वर्णं दिवे दिवे हन्तारं भङ्गुरावताम्। त्वमग्ने द्विविस्त्वमाशुषुक्षणिस्त्वमद्भ्यस्त्वमस्मनस्परि। त्वं वनेभ्यस्त्वमोषधीभ्यस्त्वं नृणां नृपते जायसे शुचिः। देवस्य त्वा सवितुः प्रसवेऽश्विनोर्बाहुभ्यां पूषणो हस्ताभ्याम्। पृथिव्याः सधस्थादग्निं पुरीख्यमङ्गिरस्वत्खनामि। ज्योतिष्मन्तं त्वाग्ने सुप्रतीकमजस्रेण भानुना दीद्यतम्। शिवं प्रजाभ्यो हिगुंसन्तं पृथिव्याः सधस्थादग्निं पुरीख्यमङ्गिरस्वत्खनामः। अपां पृष्ठमसि जोनिरग्नेः समुद्रमभितः पिन्वमानम्। वर्धमानो महां आचबुखरे दिवो मात्रया वरिम्णा प्रथस्व। शर्म च स्थो वर्म च स्थो छिद्रे बहुले उभे। व्यचस्वती संवसाथां भृतमग्निं पुरीख्यम्। संवसाथाग्स्वर्विदा समीची उरसात्मना। अग्निं अन्तर्भरिष्यन्ति ज्योतिष्मन्तमजस्रमित। पुरीख्योऽसि विश्वभरा अथर्वा त्वा प्रथमो निरमन्थदग्ने। त्वामग्ने पुखरादध्यथर्वा निरमन्थत। मूर्ध्नो विश्वस्य बाघतः तमुत्वा दध्यङ्रेखेः पुत्र एधे अथर्वणः वृत्रहणं पुरन्दरम् तमुत्वा पाथ्यो ब्रेखा समेधे दस्युहन्तमम् धनञ्जयगुं रणे रणे सीदहोतः स उलोके चिकित्वान् सादया यज्ञगुं शुक्रे तस्य जोनौ देवाविर्देवान् हविखा जजास्य गणे बृहद्यजमाने वयोधाः निहोता होतृखदने विदानस्त्वेको दिदिवाङ् असदत्सु दक्ष्यः अदब्धपरतपरमतिर्वसिष्ठः सहस्रम्भरः शुचिजिह्वो अग्निः सगुंसेदस्वमहां अशिशो च स्वदेववीतमः विधूममग्ने अरुखं मियेध्यसृज प्रस्तस्तदरे सतम् अपो देवीरुखसृज मधुमतिरयक्ष्माय प्रजाभ्यः तासामास्थानादुज्जिहतामोखदयः सुपिप्पलाः सन्ते वायुर्मातरिष्वा दधातु तानाया हृदयं जद्विकस्तम् जो देवानां चरसि पराणथेन कस्मै देवबखडस्तु तुभ्यम् सुजातो ज्योतिखा सह शर्मवरुथमा सदस्वः वासो अग्ने विश्वरूपगुं संव्ययस्व विभावसु उदुतिष्ठ सध्वरावानो देव्याधिया दृशे च भासा बृहता शुशुक्वनेराग्ने जाहि सुषस्तिभिः ऊर्ध्व ऊखुण ऊतये तिष्ठा देवो न सविता ऊर्ध्वो वाजस्य सनिता जदञ्जिभिर्भागद्भिर्विभयामहे स जातो गर्भो अशिरो दस्योरग्ने चारुर्बिभ्रेत ओखधिखु चितरः शिशुः परितमागुसिक्त्वन्प्रमातृभ्यो अधिकनिक्रदग्धाः स्थिरो भव वीड्वङ्ग आशुर्भव वाज्यर्वन्न पृथुर्भव सुखदस्त्वमग्नेः पुरीखवाहनः शिवो भव प्रजाभ्यो मानुषीभ्यस्त्वमङ्गिरः माद्या वा पृथिवी अभिशोचिर्मान्तरिक्षं वनस्पतीन् प्रैतुबाजी कनिक्रदन्नानददरासवः पत्वा भरन्नग्निं पुरीख्यं मापाद्यायुखः पुरा बृखाग्निं बृखणं भरन्नपाङ्गर्भगुं समुद्रियम् अग्न आयाहि वीतये ऋतगुं सत्यामृतगुं सत्यामग्निं पुरीख्यमङ्गिरस्वध्वरामः ओखधयः प्रतिमो दध्वमग्निमेतगुं शिवमायन्तमभ्यत्र जुखुमाः व्यस्यन्निष्वा अनिरा अमीवा निखिदन्नो अपदुर्मतिञ्जहि ओखधयः प्रतिगृह्णीत पुखभवतीः सुपिपलाः। अयं वो गर्भऋत्वियः प्रत्नग्ं सदस्थमासदत विपाजसा पृथुना शोशुचानो बाधसो द्विखो रक्षसो अमेवाः सुशर्मणो बृहतः शर्मणि श्यामग्नेरहग्ं सुहवस्य प्रणीतौ आपोहिष्ठा मयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनयथा च नः मित्रः सग्गुं सृज्य पृथिवीं भूमिं च ज्योतिखासः सुजातं जातवेदसमयक्ष्मायत्वा सग्गुं सृजाविं प्रजाभ्यः रुद्राः सग्गुं सृज्य पृथिवीं बृहज्ज्योतिः समेधिरे तेखां भानुरजस्रा इच्छुकुरो देवे खुरोचते सग्गुं सृष्टां वसुभिरुदुरेध्वीरैः कर्मण्यामृदम् हस्ताभ्यां मृद्वीं कृत्वा सिनीवाली कृणोतु ताम् सिनीवाली सुखपर्दा सुकुरीरासौपशा सा तुभ्यमदिते मज्जोखां दधातु हस्तयोः उखां कृणोतु शक्त्या बाहुभ्यामदितिर्धिया माता पुत्रं जथोपस्थे साग्निं बिभर्तु गर्भ आ मखस्य शिरोसि बसवस्त्वा कृण्वन्तु गायतरेण छन्दसा गिरस्वध्रुवासि पृथिव्यसि धारया मयि प्रजाग्रायस्पोखङ्गौ पत्यग्ं सुवीर्जग्ं सजातान्यजमानाय रुद्रास्त्वा कृण्वन्तु त्रैष्टुभेन छन्दसा गिरस्वध्रुवास्यन्तरिक्षमसि धारया मयि प्रजाग्रायस्पो खङ्गौ पत्यग्ं सुवीर्जग्ं सजातान्यजमानाय द्वितीयास्त्वा कृण्वन्तु जागतेन छन्दसा गिरस्वध्रुवासि द्यौरसि धारया मयि प्रजाग्रायस्पो खङ्गौ पत्यग्ं सुवीर्जग्ं सजातान्यजमानाय विश्वे त्वा देवा वैश्वानराः कृण्वन्त्वानुष्टुभेन छन्दसा गिरस्वध्रुवासि दिशोऽसि धारया मयि प्रजाग्रायस्पो खङ्गौ पत्यग्ं सुवीर्जग्ं सजातान्यजमानाय अदितेरास्नास्यदितिष्ठे बिलं गृह्णातु कृत्वा यशा महिमुखान् मृण्मयीं जोनिमग्नये पुत्रेभ्यः प्रायच्छददितिः स्रपयानिति बसवस्त्वा धूपयन्तु गायतरेण छन्दसा गिरस्वदुदरास्त्वा धूपयन्तु त्रैष्टुभेन छन्दसाङ्गिरस्वदादित्यास्त्वा धूपयन्तु जागतेन छन्दसा गिरस्वद्विश्वे त्वा देवा वैश्वानरा धूपयन्त्वानुष्टुभेन छन्दसा गिरस्वदिन्द्रस्त्वा धूपयतु वरुणस्त्वा। धूपयतु विष्णुस्त्वा धूपयतु अदितिष्ट्वा देवी विश्वदेव्यावती पृथिव्याः सदस्ते अङ्गिरस्वत्खनत्ववट देवानां त्वा पत्न्यर्देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्ते अङ्गिरस्वदधतुके दिखणास्त्वा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्ते अङ्गिरस्वदभिन्धथा मुखे वरोत्रेष्ट्वा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्ते अङ्गिरस्वच्छ्रपयन् तुखेऽग्नास्त्वा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्ते अङ्गिरस्वतपचन्तुखे जनयस्त्वा छिन्नपतरा देवीर्विश्वदेव्यावतीः पृथिव्याः सदस्ते अङ्गिरस्वत्पचन्तुखे मित्रस्य चारेखणे धृतवो देवस्य सानसे द्युम्नं चित्रस्रवस्तमं देवस्त्वा सवितोऽध्वपतु सुपाणिः स्वङ्गुरिः सुबाहुरुतशक्त्या अभ्यथमाना पृथिव्यामाशा दिश आप्रेण उत्थाय बृहति भवोदुतिष्ठध्रुवा त्वं मित्रेतान्त उखा परिदधाम्यभित्या एखामा भेदि वसवस्त्वा श्रेन्दन्तो गायतरेण छन्दसा गिरस्वदुदरास्त्वा श्रेन्दन्तु त्रैष्टुभे न छन्दसाङ्गिरस्वदा द्वितीयास्त्वा श्रेन्दन्तो जागतेन छन्दसा गिरस्वदिस्वे त्वा देवा वैश्वा नरा आश्रेन्दन्त्वा नुष्टुवेन छन्दसा गिरस्वत आकूतिमग्निं प्रयुजग्स्वाहा मनोमेधा मग्निं प्रयुजग्स्वाहा चित्तं विज्ञातमग्निं प्रयुजग्स्वाहा वाचो विधृतिमग्निं प्रयुजग्स्वाहा प्रजापतये मनवे स्वाहा नये वैश्वानराय स्वाहा विश्वो देवस्य नेत्वर्मर्तो भूरेत सख्यम् विश्वो राय इखुद्यति द्युम्नं वृणेत पुख्यसे स्वाहा मासु भित्ता मासुरिखोऽम्बधिष्णो वीराय स्वासु अग्निश्चेदङ्कारिख्याथः दृग्गुंहस्वदेवि पृथिवी स्वस्तय आसुरी माया स्वधया कृतासि जुष्टं देवेभ्य इदमस्तु हव्यमरिष्टा त्वमुदिः जज्ञे अस्मिन् दुरन्नः सर्पिरासुतिः रत्नो होता वरेण्यः सहस्पुत्रो अद्भुतः परस्या अधिसम्बतो वरां अभ्यातर जतराहमस्मितां अव परमस्याः परावतरोहिदस्व इहा गहि पुरेख्यः पुरुप्रियोऽग्ने त्वन्तरामृधः जदग्ने कानि कानि चिदाते दारूणि दधद्मसि सर्वं तदस्तु ते घृतं तजुहस्वजविष्ठ्य जदत्युपज्युभिका जध्वम्रो अतिसर्पति सर्वं तदस्तु ते घृतं तजुहस्वजविष्ठ्य अहरहर प्रयावं भरन्तो स्वाय वतिष्ठते घासमस्मि। रायस्पोखेन समिखा मदन्तोऽग्ने माते प्रतिवेशारिखाम। नाभा पृथिव्याः समिधाग्ने अग्नौ रायस्पोखाय बृहते हवामहे। इरं मदं बृहं दुग्धं जजतरञ्जेता रमग्निं प्रीतना सुसासहिम। जाहासेना अभित्वरिराव्याधिनि रुगणा उत जेस्तेना जे च तस्करास्तांस्ते अग्ने पिदधाम्यास्ये। दगुष्टराभ्यां मलें लुञ्जम्भे तस्करां उत हनुभ्यागुस्तेनां भगवस्तांस्त्वङ्खा दशुखादितान्न। जे जने कुमलिं लवस्तेन ससत्करा वने। जे कक्षे ख्वघायवस्तांस्ते ददामि जम्भयोः। जो अस्मभ्यमरातीयाद्यश्च नो द्वेखते जनः। निन्दाद्यो अस्मान् दिप्सा च सर्वन्तं भस्मसा कुरु। सगुंसितं मे ब्रह्म सगुंसितं बीर्जं बलं सगुंसितं क्षत्रं जिष्णुजस्या हमस्मि पुरोहितः। उदेखां बाहु अतिरमुद्वर्चो अथो बलं क्षीणोमि ब्रह्मणा मित्रान्नुन्नयामि स्वां अहम्। अन्नपतेन स्यानो देज्झनमि वस्य सुक्मिणः। प्रप्रदातारन्तारिख ऊर्जन्नो धेहि द्विपदे चतुष्पदे। हरिः ॐ। इति श्रीवाजसनेय संहितायाम् एकादशोऽध्यायः। श्री वेदपुरुषाय नमः। हरिः ॐ।